श्रीपितृस्तोत्रम् अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितृन्यप्तसु दधावपि नक्षत्राणां ग्रहाणां च वाययोग्रनभस्तथा द्यावा पृथिव्यो वयोश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रस्य सर्वलोक नमस्कृतान् अक्षयश्च सदा दात्रन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरां तथा नमस्यामि तथा सोमं पित्रं जगतामहम् अग्निरूपांस्तु तथैवान्यान् नमस्यामि पितॄनहम् अग्रिशो ममयं विश्वं यद् एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितृन्यप्तसु दधावपि नक्षत्राणां ग्रहाणां च वाययोग्रनभस्तथा द्यावा पृथिव्यो वयोश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रस्य सर्वलोक नमस्कृतान् अक्षयश्च सदा दात्रन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरां तथा नमस्यामि तथा सोमं पित्रं जगतामहम् अग्निरूपांस्तु तथैवान्यान् नमस्यामि पितॄनहम् अग्रिशो ममयं विश्वं यद् एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितृन्यप्तसु दधावपि नक्षत्राणां ग्रहाणां च वाययोग्रनभस्तथा द्यावा पृथिव्यो वयोश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रस्य सर्वलोक नमस्कृतान् अक्षयश्च सदा दात्रन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरां तथा नमस्यामि तथा सोमं पित्रं जगतामहम्
अग्निरूपांस्तु तथैवान्यान् नमस्यामि पितॄनहम्। अग्रिशो ममयं विश्वं यद् एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारिचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदां। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄन्नप्तसु दधावपि। नक्षत्राणां ग्रहाणां च वाययोग्रनभस्तथा ध्यावा पृथिव्यो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रस्य सर्वलोक नमस्कृतान् अक्षयश्च सदा दात्रन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरां तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तु तथैवान्यान् नमस्यामि पितॄनहम्। अग्रिशो ममयं विश्वं यद् एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारिचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदां। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄन्नप्तसु दधावपि। नक्षत्राणां ग्रहाणां च वाययोग्रनभस्तथा ध्यावा पृथिव्यो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रस्य सर्वलोक नमस्कृतान् अक्षयश्च सदा दात्रन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरां तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तु तथैवान्यान् नमस्यामि पितॄनहम्। अग्रिशो ममयं विश्वं यद् एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारिचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदां। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄन्नप्तसु दधावपि। नक्षत्राणां ग्रहाणां च वाययोग्रनभस्तथा ध्यावा पृथिव्यो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रस्य सर्वलोक नमस्कृतान् अक्षयश्च सदा दात्रन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय
सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरां तथा नमस्यामि तथा सोमं पित्रं जगतामहम् अग्निरूपांस्तु तथैवान्यान् नमस्यामि पितॄनहम्। अग्रिशो ममयं विश्वं यद् एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितृन्यप्तसु दधावपि नक्षत्राणां ग्रहाणां च वाययोग्रनभस्तथा ध्यावा पृथिव्यो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रस्य सर्वलोक नमस्कृतान् अक्षयश्च सदा दात्रन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरां तथा नमस्यामि तथा सोमं पित्रं जगतामहम् अग्निरूपांस्तु तथैवान्यान् नमस्यामि पितॄनहम्। अग्रिशो ममयं विश्वं यद् एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितृन्यप्तसु दधावपि नक्षत्राणां ग्रहाणां च वाययोग्रनभस्तथा ध्यावा पृथिव्यो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रस्य सर्वलोक नमस्कृतान् अक्षयश्च सदा दात्रन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरां तथा नमस्यामि तथा सोमं पित्रं जगतामहम् अग्निरूपांस्तु तथैवान्यान् नमस्यामि पितॄनहम्। अग्रिशो ममयं विश्वं यद् एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान्
पितृनिप्तसु दधावपि नक्षत्राणां ग्रहाणां च वाययोग्रनभस्तथा ध्यावा पृथिव्यो वयोश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रस्य सर्वलोक नमस्कृतान् अक्षयश्च सदा दात्रन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरां तथा नमस्यामि तथा सोमं पित्रं जगतामहम् अग्निरूपांश्च तथैवान्यान् नमस्यामि पितॄनहम् अग्रिशो ममयं विश्वं यद् एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितृनिप्तसु दधावपि नक्षत्राणां ग्रहाणां च वाययोग्रनभस्तथा ध्यावा पृथिव्यो वयोश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रस्य सर्वलोक नमस्कृतान् अक्षयश्च सदा दात्रन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरां तथा नमस्यामि तथा सोमं पित्रं जगतामहम् अग्निरूपांश्च तथैवान्यान् नमस्यामि पितॄनहम् अग्रिशो ममयं विश्वं यद् एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितृनिप्तसु दधावपि नक्षत्राणां ग्रहाणां च वाययोग्रनभस्तथा ध्यावा पृथिव्यो वयोश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रस्य सर्वलोक नमस्कृतान् अक्षयश्च सदा दात्रन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरां तथा नमस्यामि तथा सोमं पित्रं जगतामहम् अग्निरूपांश्च तथैवान्यान् नमस्यामि पितॄनहम् अग्रिशो ममयं विश्वं यद् एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः इति श्रीपितृस्तोत्रं सम्पूर्णम्।